शुक्रेण ज्योतिर्गुंसि समनुप्रविष्टः प्रजापतिश्च निगर्भे अन्तः यस्मिन् निरतं सञ्चरितैः सर्वं यस्मिन् देवा अभिविश्वे निषेदुः तदेव भूतं तदुपद्यमा इदन्तरक्षरे परमे व्योमन् येनावृतं कञ्चनिवं मणिं च येनादित्यस्तवनि तेजसा राजसा च यमन्तः समुद्रे कवयो वयन्ति यदक्षरे परमे प्रजाः यतः प्रसूता जगतः प्रसूतितो येन जीवान् यशसश्च भूम्याम् यदोषधीभिः पुरुषान् पशुभिश्च विवेश भूतानि चराचराणि अतः परन्नान् यदनीयसगुंहि परात् परञ्जन्महतो महान्तम् यदेकमव्यक्तमनन्तरूपं विश्वं पुराणं तमसः परस्तात् तदेव तं तदु सत्यमाहुस्तदेव ब्रह्म परमं कवीनाम् ईशापूर्तं बहुधा जातं जायमानं विश्वं विवर्ति भुवनस्य नाभिः तदेवाग्निस्तद्वायुस्तत्सूर्यस्तदु चन्द्रमाः तदेव शुक्रममृतं तद्ब्रह्म तदापस्स प्रजापतिः सर्वे निमेषा जग्गिरे विद्युतः पुरुषादि कलामुहूर्ताकाशाश्चाहोरात्राश्च सर्वशः अर्धमासा मासार्धवः संवत्सरश्च कल्पन्ताम् स आपः प्रदुहे उभे इमे अन्तरिक्षमथो सुवः नैनमोर्ध्वं न दिव्यं च न मध्ये परिचक्रवत् न तस्येषे कश्चन कस्य नाम महद्यशः न सन्दृशे तिष्ठति रूपमस्य न चक्षुषा पश्यति कश्चनैनं हृदा मनीषा मनसा विवृत्तो ययेनं विदुरमृतास्ते भवन्ति अग्निः सम्भूतो हिरण्यगर्भ इत्यशो एष हि देवप्रदिशोऽनु सर्वा पूर्वो हि जातः समुगर्भे तन्तः स विजायमानः स जनिष्यमानः प्रत्यङ्मुखाः तिष्ठति विश्वतो मुखः विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्त उत विश्वतस्पात् सम्बाहुभ्यां नवति सम्पदर्पणे द्यावा पृथिवी जनयन् देव एकः वेदस्तत्पश्यन् विश्वा भुवनानि विद्वान् यत्र विश्वं भवत्येकनीलम् यस्मिन् नितरुं सञ्चरितैकं सहोदः प्रोतश्च विभुः प्रजासु प्रदपोचे अमृतन्तु विद्वान् गन्धर्वो नाम निहितं गुहासु त्रीणि पदा निहिता गुहासु यस्ते सवितुर्विदासुते
धीमहि तन्नो गरुडः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् वज्रनकाय विद्महे तीक्ष्णगर्भिष्ठाय धीमहि तन्नो नारसिंहः प्रचोदयात् भास्कराय विद्महे महद्वितिकराय धीमहि तन्नो आदित्यः प्रचोदयात् वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्निः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् सहस्रपरमा देवी शतमूला शताङ्कुरा सर्वगुं हरतु मे पापं दूर्वातु स्वप्ननाशिनी काण्डात् प्रयोहन्ति परुषपरि देवानो दूर्वे प्रदनु सहस्रेण शतेन च या शतेन प्रदनोति सहस्रेण विरोहसि तस्यास्ते देवीत्यगे विजयमहमिषा वयम् अश्वक्रान्ते रथक्रान्ते विष्णुक्रान्ते वसुन्धरा शिरसा धारयिष्यामि रक्षस्व मां पदे पदे भूमिर्धेनुर्धरणी लोकधारिणी उद्धृता शिवराजेन कृष्णेन शतबाहुना मृत्तिके हनने पापं यन्मया दुष्कृतं कृतं मृत्तिके ब्रह्मदत्तासि काश्यपेनाभिमन्त्रिता मृत्तिके देहि मे पुष्टिं त्वयि सर्वं प्रतिष्ठितं मृत्तिके प्रतिष्ठिते सर्वं तन्मे निर्मुदमृत्तिके तया हतेन पापेन गच्छामि परमां गतिं यजैन्द्रभयामहे ततो नो अभयं कृति भगवञ्चद्वितवदन्तभूतये विद्विषो विमृतोदयि स्वस्तिदा वृषस्पतिर्वृत्रः विमृतो वृषि वृषेन्द्रः प्रणयेतु न स्वस्तिदा अभयङ्करः स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्षो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्ददातु आपान्तमन्युस्तुपलप्रभर्माधुरिशिवीमाञ्चरुमाधु वृजीषि सोमो विश्वान्यपदासनानि मानुवागिन्द्रं प्रतिमानानि देवुः ब्रह्मयज्ञानं प्रथमं पुरस्ताद्विषीमतः सुरुचो वेन आवः स बुद्धिया उपमा अस्य विष्टाः सदश्च योनिमसदश्च विवः योनापृथिविभवान् विश्वरा निवेशनि यच्छानः शर्म सप्रताः गन्धद्वारां दुरादर्शां नित्यपृष्टां करीषिणीं ईश्वरेकं सर्वभूतानां तामिहोपक्वये श्रियं श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु विष्णुमुखा वै देवाच्छन्दो विमानलोकानवदैर्यमभ्यजयन् महापुण्येन्द्रो वज्रवागुषोडशी शर्म यच्छतु स्वस्ति नो भगवा करोतु हन्तु पाप्मानयो अस्मान् वेत्ति सोमानग्स्मरणं कृणहि ब्रह्मणस्पदे कक्षीवन्तं यमौषिजं शरीरं यज्ञशमनं कुशीलं तस्मिन् शीतधियो अस्मान् वेत्ति चरणं पवित्रं विदलं पुराणं येन भूतस्तरति दुष्कृतानि तेन पवित्रेण शुद्धेन भूता अधिपाप्मानमरादिन्तरेण सजोषा इन्द्रचरणो मरुद्भिः सोमं विववृत्रहञ्चूरविद्वान् जयशत्रुः प्रबन्धो नस्वाधाभयं कृणि विश्वतोनः सुमित्रा नमापवोषयः सन्तु दुर्मित्रा तस्मै भूयात् सूर्यो अस्मान् वेत्ति च वयं विष्मः आपो निष्ठामयो भुवस्थानभूत्ये ददातः महेरणाय चक्षसे यो वश्यमतमोरसस्तस्य पादयते नः उषतीव मातरः तस्मा अरङ्गमामभोजस्य क्षयाय जिन्वः आपो जनेता जनः हिरण्यशृङ्गं वरुणं प्रपद्ये तीर्थं मे देहि याजिनः यन्मया भुक्तमसाधूनां पापेभ्यश्च प्रतिग्रहः यन्मे मनसा भाषा कर्मणा वा दुष्कृतं कृतं कन्न इन्द्रो वरुणो बृहस्पतिः सविता च पुनन्तु पुनः पुनः नमोऽग्नये सुमते नमनिन्द्राय नमो वरुणाय नमो वारुण्यै नमोऽभ्यः यदपां क्रूरं
ज्योतिरादि आज्ञज्वलति ज्योतिरहमस्मि ज्योतिर्ज्वलति ब्रह्माहमस्मि योऽहमस्मि ब्रह्माहमस्मि अहमस्मि ब्रह्माहमस्मि अहमेवाहं माञ्जुहोमि स्वाहा अकार्यकार्यकीर्तिस्तेनो भ्रूणः कुरुतल्पः वरुणो पाठमदशस्तस्मात् पापात् प्रमुच्यते प्रजो भूमि स्वमागं लोकयस्व प्रवदन्ति धीराः आग्रान् समुद्रप्रतमेरिधर्मं जनयन् प्रजाभुवनस्य राजाः वृषापवित्रे अधिसानो अव्ये बृहत्सोमो वावृते सुमान इन्द्रो रातवे दशे सुतवाम सोममरात्रि यतोदितः विवेदः सनपरिदधति दुःखानि विश्वानावेव सिन्धुं दुरितात्यग्निः तामहतिवर्णान् तपसान् ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टान् दुर्गां देवीं शरणमहं प्रपद्ये सुदर्शितरसेनाः अग्ने त्वं वारयानव्यो अस्मान् स्वस्ति हरि दुर्गाणि विश्वाः ऊश्च पृथ्वी बहुगान उर्वी भवातोकाय तनयाय शय्योः विश्वानि नो दुर्गः जातवे तस्मिन् नावातुलिवानि वर्षि अग्ने अत्रिवन्मनसा गृहाणोऽस्माकं बोध्यविदातनूनाः मृतनादिलघुं सहमानमुग्रमग्निरुङ्गुरेव परमात् सरस्तात् सनः परिषदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिनवीभ्यो अध्वरेषु सनाच्यमोतानभ्यश्चससि स्वाञ्चाग्ने धर्मं विप्रयस्वास्मभ्यं च सौभगमायजस्व गोविजुष्टमयितो निषिक्तं तवेन्द्रविष्णो ननुसञ्चरेम नाकस्य पृष्ठमयिसंवसा नो वैष्णवीं लोकैरमालयन्तान् भूरन्नमग्नये विदुर्यै स्वाहा भुवोन्नं वायवेऽन्तरिक्षाय स्वाहा सुवर्णन्नमादित्याय दिवे स्वाहा भूर्भुवस्सुवर्णं चन्द्रमसे दिव्यः स्वाहा नमो देवेभ्यः स्वदा पितृभ्यो भूर्भुवस्सुवर्णमो भूरग्नये विदुर्यै स्वाहा भुवो वायवेऽन्तरिक्षाय स्वाहा सुवरादित्याय दिवे स्वाहा भूर्भुवस्सुवश्चन्द्रमसे दिव्यः स्वाहा नमो देवेभ्यः स्वदा पितृभ्यो भूर्भुवस्सुवर्णमो भूरग्नये च पृथिव्यै च महते च स्वाहा भुवो वायवे चान्तरिक्षाय च महते च स्वाहा सुवरादित्याय च दिवे च महते च स्वाहा भूर्भुवस्सुवश्चन्द्रमसे च नक्षत्रेभ्यश्च दिग्भ्यश्च महते च स्वाहा नमो देवेभ्यः स्वदा पितृभ्यो भूर्भुवस्सुवर्णमो पाहिनो अग्नयेदसे स्वाहा पाहिनो विश्ववेदसे स्वाहा यज्ञं पाहि विभावसो स्वाहा सर्वं पाहि शतक्रतो स्वाहा पाहिनो अग्नयेकया पाह्युतद्वितीयया पाह्यूर्जं तृतीयया पाहि दीर्घश्च दशभिर्वसो स्वाहा यच्छन्दसां वृषभो विश्वरूपच्छन्दोभ्यश्चन्दायस्या विवेश तथातुं शिक्ष्य पुरोवाचोपनिषदिन्द्रो ज्येष्ठ इन्द्रियाय ऋषिभ्यो नमो देवेभ्यः स्वदा पितृभ्यो भूर्भुवस्सुवश्चन्दवो नमो ब्रह्मणे धारणं मे अस्मनिराकरणं धारयिता पूजा सन्तर्णयो श्रुतं माच्यो ममामुष्यवो कृतं तव सत्यं तव श्रुतं तव शान्तं तवो तवस्तव शवस्तवो दानं तवो यज्ञं तवो भूर्भुवस्सुवर्णमैतदुभासेतत्तवः यदा वृक्षस्य सम्पुष्पितस्य दूरात् गन्धो वा एवं पुण्यस्य कर्मणो दूरात् गन्धो वासि यथा सिधारां तदेव इतामग्रामे युगे युगे अवादिपयिष्यामि रक्तं पतिष्यामि एवमुदात् आत्मानं जुगुप्सेत् अनोरणीयान् महतो महीयान् आत्मा गुहायान् निहितोऽस्य गन्धोः तमः क्रतुं पश्यति वीतशोको धातुप्रसादान् महिमानमीशं सप्तप्राणा प्रभवन्ति तस्मात् सप्तार्चितः समितः सप्तजिह्वाः सप्त इमे लोकाये चरन्ति प्राणा गुहाशयान्
ब्रह्मा देवानां पदवी कवीनां ऋषिर्विप्राणां महिषो मृगाणां शेनो मित्राणां विश्वदिग्गणानां सोमः पवित्रमत्ते दिवेवन्ने अजामयेतां लोहितशुक्लकृष्णां भक्तिं प्रजां जनयन्तीं स्वरूपान् अयोध्येतो दृशमानो दृशेते जवाद्येनां पुत्रभोगामयो अन्यः अपुंसत्सुचिदत्पशुरन्तरिक्षदत्तोदारे निषदतिरज्जुगोणवत् निषद्वरसद्रसद्यो वसदब्जा गोजारुगजा अद्रिजारुतं बृहत् घृतं विनिक्षिरे घृतमस्य योनिर्घृते श्रुतो घृतमुपस्य धामः अनिष्वतमापरमादे स्वस्वाहा कृतं वृषभवक्षिहव्यं समुद्रादूर्भिर्मधुमागुं उदारनुभागुं सुनासममृतत्वमानते घृतस्य नाम गुप्तिं यदस्ति जिह्वा देवानाममृतस्य नाभिः वयं नाम प्रप्रभामा घृतेनास्मिन् यज्ञे धारयामा नमोभिः उपब्रह्मा शुभवचस्य मानं चतुश्शृङ्गोवती गौरवेतत् चत्वारि कृष्णात्रयो अस्य पादाभ्ये शीर्षे सप्तहस्तासो अस्य कृताबद्धो वृषभोरोरवीतिमहो देवो वर्त्यागुम् आविवेश कृताहितं परिविर्बुध्यमानं कविदेवासो कृतमन्तविन्दन् इन्द्र एकं सूर्य एकं जजानहेनादेककृष्वदयानिष्टचक्षुः यो देवानां प्रथमं पुरस्ता विश्वादियो रुद्रो महर्षिः हिरण्यगर्भं पश्यत जायमानकं सनो देवशुभया स्मृत्या संयुनक्तो यस्मात् परन्नाकरणमस्ति किञ्चित्यस्मान्नानीयो न जायोऽस्ति कश्चित् वृक्ष इव स्तब्धो दिविचित्तस्येकस्येनेदं पूर्णं पुरुषेण सर्वं न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः परेण नाकं निहितं गुहायां विभ्राजतेजयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्था संन्यासयोगाभ्यनयशुद्धसत्त्वाः ते ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ति सर्वे दर्शनं विपापं परमेश्वभूतं यत्पुण्डरीकं गुरमध्यसर्गस्थं तत्रापि चक्रं गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यं यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिहीनस्य परः स महेश्वरः सरस्वतीशं देवं विश्वाक्षं विश्वशम्भुवं विश्वन्नारायणं देवमक्षरं परमं पदं विश्वतः परमान् नित्यं विश्वन्नारायणं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरं शाश्वतं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणपरः नारायणपरं ब्रह्मतत्त्वं नारायणपरः नारायणपरो ध्याता ध्यानं नारायणपरः यच्च किञ्चित् जगत्सर्वं दृश्यते श्रूयते वा अन्तर्बहिः च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कलिगुं समुद्रेन्दं विश्वशम्भुवं पद्मकोशप्रतीकाशुं हृदयं चाप्यधोमुखम् अधो निश्चापितस्यान्तेनाभ्यामुपरितिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगुं शिलाभिस्कुलं पत्याकोशसन्निभं तस्यान्ते शिशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य
Swahha
विश्वायुः सर्वमसि सर्वायुरभिपूर्वं गायत्रीमावाहयामि सावित्रीमावाहयामि सरस्वतीमावाहयामि शब्दऋषीमावाहयामि श्रियमावाहयामि गायत्र्या गायत्री षड्वो विश्वामित्रऋषिः सविता देवताग्निर्मुखं ब्रह्मा शिरो विष्णुर्हृदयं रुद्रशिवा पृथिवी यो निप्राणानाद्यानो दानसमाना सप्राणा श्वेतवर्णा सान्ध्याय सहोत्रा गायत्री चतुर्विंशत्यक्षरा त्रिपुरा षट्पुष्टि पञ्चशीर्षोपनयने विनियोग सत्यं वै तत्र समाभो ज्योतिरसो ब्रह्मभूर्भुवस्सुवरो ब्रह्ममेधुमां मधुमेधुमां ब्रह्ममेव मधुमेधुमां यास्ते सोम प्रजावत्सो विशोभं दुष्मप्नहं दुरुष्यः यास्ते सोम प्राणायुस्तान्योमि त्रिसुवर्णमयाजितं ब्राह्मणाय दद्यात् ब्रह्महत्यां वा एते ग्रन्थि ये ब्राह्मणास्त्रिसुवर्णं पठन्ति ते सोमं प्राप्नुवन्ति आसहस्रात् पङ्क्तिं पुनन्ति ॐ ब्रह्ममेधया मधुमेधया ब्रह्ममेव मधुमेधया अद्यानो देव समितं प्रजावत्सारी सौभगं परादुष्वप्यगुंसुवा विश्वानि देव समितद्गृहाणि परासुवा यद्भद्रं तन्महासुवा मधुवातारुकायते मधुक्षरन्ति सिन्धवः माध्वीर्न सन्तोषतीः मधुनक्रमुदोषसि मधुमत्पात्तिवपुङ्ग्रजः मधुव्यौरस्तु नः पिता मधुमान् नो वनस्पतिर्मधुमारुं मस्तूर्यः माध्वीर्गावो भवन्तु नः यैमन्तु सुवर्णमयाजितं ब्राह्मणाय दद्यात् भ्रूणाद्यां वा एते ग्रन्थि ये ब्राह्मणास्तु सुवर्णं पठन्ति ते सोमं प्राप्नुवन्ति आसहस्रात् पङ्क्तिं पुनन्ति ॐ ब्रह्ममेधवाः मधुमेधवाः ब्रह्ममेव मधुमेधवाः ब्रह्मदेवानां पदवी कवीनां ऋषिर्विप्राणां महिषो मृगाणां शेनो रुद्राणां विश्वदिक्पदानां पुंसोमं पवित्रमत्ते दिवेवन् पशुरन्तरिक्षसद्गोदावे विशदतिर्गुरोणसरे कृष्णशब्दवत्ससत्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 स
अन्तर्हृता मनसा भूयमानाः ऋतस्य धारा अभिचाकशीनि हिरण्ययो वेदसो मध्यमासा तस्मिन् सुवर्णा मधुकृत्कुलायि भजन्नास्ते मधुदेवताभ्यः तस्यास्ते हरयः सप्ततीरे स्वदां दुहाना अमृतस्य धारा यदिदं तु सुवर्णमयादिकं ब्राह्मणाय दद्यात् वीरहत्यां वा एते घ्नन्ति ये ब्राह्मणास्तु सुवर्णं पठन्ति ते सोमं प्राप्नुवन्ति आसहस्रात् पङ्क्तिं पुनन्ति ॐ मेधादेवी क्षमाना नमागात् विश्वाची भद्रा सुमनस्यमाना त्वया दुष्टा सुतमाना दुरुक्ता बृहत्पदेव विदते सुवीराः त्वया दुष्टर्षिर्भवति त्वया ब्रह्मागतश्रीयुतत्वया त्वया दुष्टचित्रं विन्दते वसुसानो विशस्वद्रविणो नमेते
ऊर्जस्वती पयसा बिन्वमाना सामां मेधा सुप्रतीकाचन्द्रां मयि मेधां मयि प्रजां मयि अग्निस्तेजो ददातु मयि मेधां मयि प्रजां मयि इन्द्रियं ददातु मयि मेधां मयि प्रजां मयि सूर्यो राजो ददातु अवैतु मृत्युरमृतन्नमागन्मयि वस्पतो नो अवयं कृणोतु वर्णं वनस्पते निवामिनशीयतां प्रविश्वजतान्नर्षतीपति परं मृत्यो अनुपरे पन्थान्यस्ते स्वयितरो देवयानात् चक्षुष्मदे शृण्वदे ते प्रवीरिमान् प्रजां प्रीरिषोमोकवीरान् वादं प्राणं मनसां वारभामहे प्रजापतियो भुवनस्य गोपाः स नो मृत्यो स्वायतां पार्वं वसोद्यो जीवाजरामशीमहि अमुद्रमुपस्पदे अभिषस्तेरमुञ्जः प्रत्यौपदामश्विनां मृत्युमस्मात् देवानामग्ने विषजाशतीभिः हरितुं नरन्दमनुयन्ति देवा विश्वस्येषानं वृषभं मदीनां ब्रह्मस्वरूपमनुमेतमाकाशयनं माविवदीर्विक्रमस्व चक्रैरग्निविन्दानमुभौ लोकौ सनेमहम् उभयोर्लोकयोर्वादिमृत्युन्तराम्यहम् मानियो मृत्यो मामदेवामेवलं विगृहो मा पुनमोषीः रजां मामेयगीर्षमायुरुग्रचक्षुस्वा अभिषा विजेम मानो महान्तमुदमानो अद्भगं मानौष्यन्तमुदमानौष्यकं मानो वदे पितरं मोदमातरं प्रियामानस्तनुवोरुद्धरीर्य मानस्तोकेतनये मानमायुषि मानो गोषुमानो अश्वेश्वरीर्य वीरान् मानो रुद्रपामितो वदीर्भविष्मन्तो नमसा विधेमते प्रजापते नत्वदेतान्यज्ञो विश्वा जातानि परिता बभूव यत्कामास्ते धूमस्तन्नो अस्तु वयज्ञस्यामदयो हीनां स्वस्तिता वृषस्पतिर्रुद्रः निमुदो वशी वृषेन्द्रः पुरयेतु न स्वस्तिता अभयङ्करः सर्वपदं यजामहे स्वस्तिर्पुष्टिवर्धनम् उर्वारुकमिवदनान् मृत्योर्मुक्षीयमामृतात् एते सहस्रमहिषं पाशाकृत्यो मध्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वैजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा
सुवितं मयि स्वाहा चोरस्यान्नं नवश्राद्धं ब्रह्मः गुरुतल्परः गोस्तेयं सुरापानं भ्रूणहत्यादिना शान्तिं शमयन्तु स्वाहा श्रीश्च लक्ष्मीश्च पुष्टिश्च कीर्तिं च निरतां ब्रह्मण्यं बहुपुत्रतां श्रद्धामेते प्रज्ञातुजातवेदस्सन्ददातु स्वाहा प्राणापानज्ञानोदानसमानायै शुद्ध्यन्तां ज्योतिरहं विरजामि पाप्मा भूयासग्नि स्वाहा वाङ्मनश्चक्षुश्रोत्रजिह्वाघ्राणरेतो बुद्ध्याभूतिसङ्कल्पामे शुद्ध्यन्तां ज्योतिरहं विरजामि पाप्मा भूयासग्नि स्वाहा चक्षुर्ममापुंसरुदिरमेतो मज्जास्नायवोऽस्मीति मे शुद्ध्यन्तां ज्योतिरहं विरजामि पाप्मा भूयासग्नि स्वाहा शिरःपाणिपादपार्श्वपृष्ठो दूतरचन्द्रशिष्योपस्तवायवो मे शुद्ध्यन्तां ज्योतिरहं विरजामि पाप्मा भूयासग्नि स्वाहा उत्तिष्ठ पुरुषः निकपिङ्गललोहिताक्षिदेहि तदा प्रीता मे शुद्ध्यन्तां ज्योतिरहं विरजामि पाप्मा भूयासग्नि स्वाहा ऋतुर्व्याधस्तेजो वायुराकाशा मे शुद्ध्यन्तां ज्योतिरहं विरजामि पाप्मा भूयासग्नि स्वाहा शपलस्पर्शरूपरसगन्धा मे शुद्ध्यन्तां ज्योतिरहं विरजामि पाप्मा भूयासग्नि स्वाहा मनोवाक्कायकर्माणि मे शुद्ध्यन्तां ज्योतिरहं विरजामि पाप्मा भूयासग्नि स्वाहा अव्यक्तभावैरहङ्कारै ज्योतिरहं विरजामि पाप्मा भूयासग्नि स्वाहा आत्मा मे शुद्ध्यन्तां ज्योतिरहं विरजामि पाप्मा भूयासग्नि स्वाहा
Abad Bandamo
धून्वन्दितमेन ब्रह्मचारिणः सुवरगच्छन्तमो भूतानां दुरादर्शं तमे सर्वं प्रलयितं तस्मात् तमः परमं वदन्ति शमेन शान्ता शिवमाचरन्ति शमेन नाकं मुनयोन्मनिर्गच्छमो भूतानां दुरादर्शं तमे सर्वं प्रलयितं तस्मात् क्षमः परमं वदन्ति दानं यज्ञानां स्वरूपं दक्षिणा लोके दातारकं सर्वभूतान् युवजीवन्ति दानेन दानेन द्विषन्तो मित्रा भवन्ति दाने सर्वं प्रलयितं तस्मात् दानं परमं वदन्ति धर्मो विश्वस्य जगतः प्रतिष्ठा लोके धर्मिष्ठं प्रजा उपसर्पन्ति धर्मेण पापमपनोति धर्मे सर्वं प्रतिष्ठितं तस्मात् धर्मं परमं वदन्ति प्रजननं वै प्रतिष्ठा लोके साधु प्रजायाः स्तन्तुं तन्वानः पितॄणामनुलो भवति तदेव तस्यामनुलं तस्मात् प्रजननं परमं वदन्त्यग्नयो वै त्रयी विद्या केवयानः पन्ताकारपृथिवीरनन्तरमन्वाहार्यवचनं यजुरन्तरिक्षं वामलेप्यमाहरणीयः सामसुवर्गो लोको बृहत्तस्मादग्निः परमं वदन्त्यग्निहोत्रं सायं प्रातर्गृहाणां निष्कृतिस्पृष्टं सुहृतं यज्ञक्रलूनां प्रायणं स्वर्गस्य लोकस्य ज्योतिस्तस्मादग्निहोत्रं परमं वदन्ति यज्ञमिति यज्ञेन हि देवा दिवङ्गता यज्ञेनासुरानपानुदन्त यज्ञेन
इवमितरस्य सोमपानं यद्रमते तदुपसतो यत्सञ्चरत्युपनिषद्युत्तिष्ठते च सप्रवद्यो यन्मुखं तदा हवनीयो याव्याहृयानुगृहीतस्य विज्ञानन्तरज्जुहोति यत्सायं प्रातरत्यसमिदं यत्प्रातर्मध्यं दिनं सायं च तानि समनानि ये अहोरात्रे ते दर्शपूर्णमासो ये हेत्तमासाश्च मासाश्च ते चातुर्मास्यानि यर्तवस्ते पशुबन्धाये संवत्सराश्च परिवत्सराश्च ते हर्गणाः सर्ववेदसम्भा एतत्सत्रं यन्मरणं तदवदृत एतद्वैतरामग्निहोत्रं सत्रं य एवं विद्वान् तदये प्रमीयते देवानामेव महिमानं गत्वा नित्यस्य सायुज्यं गच्छत्यतो दक्षिणे प्रमीयते पितॄणामेव महिमानं गत्वा चन्द्रमसः सायुज्यं सलोकदा आप्नोत्येतौ वै सूर्या चन्द्रमसो महिमानो ब्राह्मणो विद्वानमिदेति तस्मात् ब्रह्मणो महिमानमाप्नोति तस्मात् ब्रह्मणो महिमानमित्युपनिषत् सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः आविर्भीर्यदतो न पूर्णमाप्याय हरिवो वर्धमानः यदा स्तोतृभ्यो मयि गोत्रानुजासि भूयिष्ठभाजो पदते स्याम ब्रह्म प्रावादिष्मदन्नो माहासीत् ॐ शान्ति शान्ति शान्तिः हरिः ॐ